पुष्पैर्देवताभिवन्दनं परमात्माभिवन्दनं स्वात्माभिवन्दनं आरारतिग्रहाणां हस्तौ प्रक्षालनं हस्तैक्षतपुष्पाणि गृहीत्वा मन्त्रपुष्पाञ्जलिः जनेन जन्दमय दन्तदेवास्तानि धर्माणि प्रथमान्यधन्ना देहनाकं महिमानः कथन्त्रपूर्वे साध्याः शान्तिदेवाः त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं फलविदं ब्रह्मासि त्वं साक्षात् आत्माश्रितं घटं लक्ष्मी सत्यं लक्ष्मी अवत्वं माम् अवक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानुजानम् अवशिष्यम् अवपश्चात्ताता अवपुरस्ताता अवचोद्धराताता अवदक्षिणाताता अवचोद्धराताता धराताता सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्तं चिन्मयः त्वमानन्दमयस्तं ब्रह्ममयः त्वं सच्चिदानन्दानुतियोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्त्वतिष्ठति सर्वं जगदिदं दैलयमेषते सर्वं जगदिदं वै प्रत्येति त्वं भूमिरापो नलो नलो नभः तं चत्वारि वाक्पदानि तं गुणत्रयातीतः तं कालत्रयातीतः तं देहात्रयातीतः त्वं मूलाधारिततोऽसि नित्यं त्वां शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरम् कलादिं पूर्वमुच्चार्यादि वर्णादि तदनन्तरम् अनुस्वारः परतरः अनदेन्दुलिखिताम् तारेण रुद्रम् एतत्त्वमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारः शन्तरूपम् बिन्दोरत्तरूपम् नादासन्धानं गणितासन्धिः सैषा गणेश विद्या गणपतस्य निषिद् गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गङ्गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पार्थम्